गणेशपुराणं क्रीडाखण्ड चतुस्त्रिंशोऽध्यायः। और्वशौनकयोऽथ। कीर्तिरुवाच। ब्रूहि ब्रह्मन् शेषेण संवादं नारदेन्द्रजं। श्रुत्वा तं संशयं त्यक्त्वा तृप्तास्याममृतादिव। कवच इति तस्य वचः श्रुत्वा वक्तुं समुपचक्रमे। स मुनिरितिहासं तं संवादं नारदेन्द्रजम्। मुनिरुवाच। कदाचित् पर्यटन् शुभ्रो नारदो दिव्यदर्शनः। यदृच्छया गतशक्रं त्रिलोक्ये भ्रमणे रतः। शक्रस्तं परिपूज्यैव पप्रच्छौरवचेष्टितं। यदाह नारदो धीमांस्तच्छृणुष्व महामुने। नारद उवाच। देशे मालवसंज्ञात औरवो नाम वै द्विजः। वेदाङ्गवित्साक्षात् भानुरस्तं विना यथा। शक्तो यो मनसा स्रष्टुं पातुं हर्तुं चराचरं। धर्मपत्नीरतो नित्यं समलोष्टाश्मकाञ्चनः। मेधावी तपसा श्रेष्ठो जातवेदा इवापरः। सुमेधा नाम तस्यासीत् पत्नी परमधार्मिका। लावण्यलहरी कान्ता नानालङ्कारशोभना। रूपेण निर्जितरतेर्धिक्कृताप्सरसो गणा। पतेशुश्रूषणरता लालिता परमादरात्। तयो समभवत्कन्या साप्येताभ्यां सुललिता। नामास्याश्चक्रतुर्भो शमीकेति निजेच्छया। यद्यत् प्रार्थयते सा तं तद्दधाते पिता विभुः। सा तु कन्या रूपवती सञ्जाता सप्तवार्षिकी। तदर्थं चिन्तयामास वरार्थमौरवो गतः। धौम्यपुत्रं स शुश्राव वेदशास्त्राङ्गपारगम्। शौनकस्य मुनिशिष्यं तेजोराशिं परं मुनिम्। गुरुवाक्यरतं दान्तं गुरुशुश्रूषकं परं। मन्दारनामकं शान्तं समाहूय शुभेदिने। तां ददौ गृह्य विधिना पारिबर्हं ददौ बहु। जाते विवाहे मन्दारो ययौ स्वस्याश्रमं प्रति। यौवनस्थां तु तां ज्ञात्वा शमीकां पुनरायया। मन्दारो माणितः सम्यक् गौरवेण सुपूजितः। सम्भोज्य सुमुहूर्तेन दत्त्वा वस्त्रादिकाञ्चनं। प्रास्थापयदुभौ विप्र जामातरमथ ब्रवीत्। इयं सुता मम ब्रह्मन् दत्ता तुभ्यं विधानतः। पालयस्व बहुस्नेहात् अद्य यावन्मया यथा। प्रणिपत्यात् श्वशुरम् ओमित्युक्त्वा जगामसः। स्वमाश्रमपदं प्राप्य चिक्रीड निजभार्यया।
कदाचित् रविमुख्योऽसौ भृशुण्डी तस्य चाश्रमम् मन्दारस्य समायातो द्विरदानन भक्तिमान् रुष्टो साभणलः साक्षात् तुष्टश्चेदीश्वरोपमः तपसा निर्गता शुण्डा भृशुण्डीति च सोऽभवत् स्थूलोदरो बृहत्कायो नानालङ्कारमण्डितः ददर्श तुरोभौतं तौ मन्दारशमीक तदा विरूपमिव तं दृष्ट्वा जह सतुर्मुदा तदा सोपमानभयात्रस्तशुकोपारुणलोचनः उवाच तं मन्दमते न जानासि मदोद्धतः अहसीत् विवृतैर्दन्तैः पत्न्या सह यतस्तु माम् अतो यातं वृक्षयोणौ सर्वप्राणिविवर्जितौ कवच शापं श्रुत्वातिकठिनं सन्तप्तौ तौ बभूवतुः प्रणम्य प्रोचतुर्विप्रम् उच्चापं वक्तुमर्हसि तत ऊचे भृशुण्डी स जानन् करुणया युतः शुण्डां दृष्ट्वा कृतं हास्यं युवाभ्यां मूढभावतः शुण्डावान् देवदेवोऽसौ सुप्रसन्नो भवेद्यदा तदा युवां निजं रूपं प्राप्स्येते नात्र संशयः एवमुक्त्वा गतो यावन्मुनिराश्रममण्डलम् तावत्तौ वृक्षतां यातौ त्यक्त्वा देहौ तु मानुषो मन्दारतां च मन्दारो ब्राह्मण प्राप तत्क्षणात् शमीतां प्राप्ता सर्वतः कण्टकैर्वृता उभौ वृक्षौ प्राणिमात्रैर्वर्जितो मुनिवाक्यतः अनागतौ तौ ज्ञात्वा शौनकश्चिन्तयान्वितः मासमात्रे गतेनैव याति कस्मान्महाबलः मन्दारो यामि तं द्रष्टुं शिष्या यान्तु मया सह शीघ्रमौरवमागम्य पप्रच्छ शनकैरिदम् अणितुं शमीकां प्राप्तो मन्दार क्वास्ति तद्वद औरवोवाच मया प्रेषितदैवाशु दत्त्वा कन्यां तु तत्समम् नागतश्चेत् स्वाश्रमं स न जाने क्व गतो ह्यसौ चिन्तयामासुरथ ते औरव शौनकादयः किमुभौ बक्षितो मार्गे वृक्कव्याघ्रतरक्षुभिः अथवा निहतौ चोरैर्दष्टा वा शिविषेण वा ततस्ते त्वरिता जग्मुस्तदुदन्त बुभुत्सय क्वचित् जनावोचोर्मासमात्रमितो गतो ततोरण्ये पदे दृष्टे स्त्रीपुंसोश्चारुत्रपिनी अनुपेत्ते तयोर्ज्ञात्वा स्नात्वा ध्यात्वा विलोकयन् ज्ञात्वा भृशुण्डिना शप्तावुपहासरोषावशात् वृक्षतां गमितौ सर्वपक्षिकीटविवर्जितो
मन्दारतां तु मन्दारः शमिका शमितामपि शोचाते तावुभौ विप्रो औरवशौनकोऽपि च धौम्यपुत्रः साधुरयं मध्ये तु समुपागतः अधीतविद्यस कथं गमितो द्रुमताम्बलात् पिता श्रुत्वा त्यजेत् प्राणान् पृष्टः किं वा वदामि तम् औरवोऽपि शुशोचैनां शमिकां निजकन्यकां कवच तावुभौ परिचिन्त्यैवं न भेदो भक्तदेवयोः गणेशं परिराध्यैव मोचयाव इवावघात् जितेन्द्रिया ऊर्ध्वदृष्टि निराहारो दृढव्रतो एकाङ्गुष्ठस्थिता उर्व्यां तोषयामास तुर्मुदा ततस्तौ कृपयाविष्टो ते पाते परमं तपः षडक्षरेण मन्त्रेण देवदेवं विनायकम् एवं 12 वर्षाणि चेरतुस्तप उत्तमम् औरवकन्यकार्थं च शिष्यार्थं शौनकोऽपि च औरवकन्यकार्थं च शिष्यार्थं शौनकोऽपि च इति श्रीगणेशपुराणे क्रीडाखण्डे बालचरिते 34 अध्यायः।